नमो नमः। नवमकक्ष्यायाः मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं षष्ठस्य अभ्यासस्य तृतीयं भागं पठामः। एतस्मिन् भागे वयं लट्लकारे आत्मनेपदक्रियापदानां विषये पठामः। अवधानेन पश्यन्तु। अत्र तालिकायां कानिचन क्रियापदानि सन्ति। पठति, सेवते, चिन्तयति, चिन्तयते इत्यादीनि। एतेषां क्रियापदानां मूलरूपाणि एवं सन्ति, यथा पठति इत्यस्य मूलरूपं पठ इति, सेवते इत्यस्य मूलरूपं सेव इति, चिन्तयति, चिन्तयते इत्यनयोः मूलरूपं च चिन्त इति अस्ति। क्रियापदानां मूलरूपं धातुः इति उच्यते। अत्र पठ, सेव, चिन्त इति एते धातवः सन्ति। धातुः इत्युक्ते वर्ब रूट इति। धातवः त्रिविधाः भवन्ति, यथा परस्मैपदी, आत्मनेपदी, उभयपदी च। परस्मैपदी धातोः क्रियापदानि एवं भवन्ति, यथा पठति, गच्छति, लिखति, स्मरति, दीव्यति, पृच्छति इत्यादीनि। पठति इत्यत्र पठ धातुः अस्ति। एवमेव गच्छति इत्यत्र गम धातुः, लिखति इत्यत्र लिख धातुः, स्मरति इत्यत्र स्मृ धातुः, दीव्यति इत्यत्र दिव् धातुः, पृच्छति इत्यत्र च प्रच्छ इति धातुः अस्ति। पठ, गम, लिख इत्यादयः धातवः परस्मैपदी धातवः सन्ति। परस्मैपदी धातूनां क्रियापदेषु अन्ते ति, तः, अन्ति इति श्रूयते। आत्मनेपदी धातोः क्रियापदानि एवं भवन्ति, यथा सेवते, लभते, वन्दते, रोचते, वर्धते, मोदते इत्यादीनि। सेवते इत्यत्र सेव धातुः अस्ति। एवमेव लभते इत्यत्र लभ धातुः, वन्दते इत्यत्र वन्द धातुः, रोचते इत्यत्र ऋच् धातुः, वर्धते इत्यत्र वृद्ध धातुः, मोदते इत्यत्र च मुद् इति धातुः अस्ति। सेव, लभ, वन्द इत्यादयः आत्मनेपदी धातवः सन्ति। आत्मनेपदी धातूनां क्रियापदेषु अन्ते ते, एते, अन्ते इति श्रूयते। अधुना उभयपदिनः धातून् पश्यामः। उभयम् अर्थात् दोनों, बोत्। उभयं पदं यस्य धातोः भवति सः उभयपदी धातुः भवति। अर्थात् उभयपदी धातोः परस्मैपदे, आत्मनेपदे च इति द्वयोः पदयोः रूपाणि भवन्ति। यथा ह्र इति धातोः हरति, हरते, भज धातोः भजति, भजते, याच् धातोः याचति, याचते, कृ धातोः करोति, कुरुते, दा धातोः ददाति, दत्ते इति रूपाणि भवन्ति। अत्र हरति, भजति, याचति, करोति, ददाति
एतानि क्रियापदानि परस्मैपदे सन्ति। हरते, भजते, याचते, कुरुते, दत्ते। एतानि क्रियापदानि आत्मनेपदे सन्ति। हृ, भज, याच, कृ, दा इत्यादयः धातवः उभयपदिधातवः सन्ति। एवं वयम् अत्र दृष्टवन्तः यत् केचन धातवः परस्मैपदिनः, केचन च आत्मनेपदिनः भवन्ति, केचन उभयपदिनः भवन्ति। संस्कृते प्रायः 2000 धातवः सन्ति। तेषु के परस्मैपदिनः, के आत्मनेपदिनः, के च उभयपदिनः सन्ति इति भवन्तः अग्रे पठिष्यन्ति। अधुना अधोलिखितं सम्भाषणं शृण्वन्तु। भो तपन, नमस्ते। कथं विद्यालयं न आगतः? मम पितामहः ज्वरपीडितः, अहं तं सेवे। भो तपन, कोऽस्ति? मम मित्रं दिवाकरः। पितामह, वन्दे। चिरञ्जीव, मम ज्वरः वर्धते, शिरोवेदना अपि वर्तते। तपन, त्वम् अत्रैव तिष्ठ, यावत् अहं वैद्यम् आनयामि। चिरञ्जीवतम्, ये बालाः वृद्धान् सेवन्ते ते सदा शोभन्ते, यशः च लभन्ते। आत्मनेपदस्य प्रत्ययान् स्मरन्ति किल? समीचीनम्। प्रथमपुरुषे एकवचने ते, द्विवचने इते, बहुवचने अन्ते, मध्यमपुरुषे से, इथे, द्वे, उत्तमपुरुषे च ये, आवहे, आमहे इति प्रत्ययाः भवन्ति। तर्हि इदानीम् एतस्मिन् संवादे यानि क्रियापदानि आत्मनेपदे सन्ति तानि रेखाङ्कितानि कुर्वन्तु। द्वितीये वाक्ये सेवे इति क्रियापदम् आत्मनेपदे अस्ति। सेव् धातोः उत्तमपुरुषे एकवचने सेवे इति भवति। ततः संवादस्य अन्यस्मिन् वाक्ये वन्दे इति क्रियापदम् आत्मनेपदे अस्ति। अत्र वन्द् इति धातुः अस्ति। लट्लकारस्य उत्तमपुरुषस्य एकवचने वन्दे इति क्रियापदं भवति। अग्रिमवाक्ये वर्धते इति क्रियापदम् अस्ति। एतत् वृद्धधातोः लट्लकारस्य क्रियापदम् अस्ति। वर्तते इति अग्रिमं क्रियापदम् अस्ति। अत्र वृत् इति धातुः लट्लकारः च अस्ति। अन्तिमे वाक्ये क्रियापदत्रयम् आत्मनेपदे अस्ति। सेवन्ते, शोभन्ते, लभन्ते इति च। सेव् धातोः सेवन्ते इति क्रियापदम् अस्ति। शुभधातोः च शोभन्ते इति क्रियापदम् अस्ति। लभधातोः लभन्ते इति क्रियापदम् अस्ति। क्रियापदत्रयमपि लट्लकारस्य प्रथमपुरुषस्य बहुवचने अस्ति। इदानीम् आत्मनेपदम् इतोपि कुत्र भवति इति पठामः। सर्वदा स्मरन्तु, कर्मणि प्रयोगे सर्वत्र आत्मनेपदमेव भवति इति। सावधानं शृण्वन्तु। कर्तरिप्रयोगे परस्मैपदम् आत्मनेपदम् इति द्वयम् अपि भवति। यथा माता भोजनं पचति इति परस्मैपदे, माता भोजनं पचते इति च आत्मनेपदे भवति। किन्तु कर्मणि प्रयोगे सर्वदा आत्मनेपदम् एव भवति। उदाहरणार्थम् अधोलिखितानि वाक्यानि पठन्तु। अहं गृहं गच्छामि, मया गृहं गम्यते, सा गीतां पठति, तया गीता पठ्यते, अहं भोजनं करोमि, मया भोजनं क्रियते।
एतानि वाक्यानि कर्तरि सन्ति, एतानि च कर्मणि सन्ति। कर्मणि सर्वदा आत्मनेपदमेव भवति। अतः एव अत्र क्रियापदानाम् अन्ते सर्वत्र ते, अन्ते इत्यादि श्रूयते। अत्र कदापि गम्यति, पठ्यति, क्रियति इतिवत् क्रियापदानि न भवन्ति। अर्थात् क्रियापदानाम् अन्ते ति, अन्ति इत्यादि न श्रूयते। इतोपि कर्मणि प्रयोगस्य विषये विस्तारपूर्वकं भवन्तः अग्रिमासु कक्ष्यासु पठिष्यन्ति। अधुना अधोलिखितवार्तालापे आत्मनेपदी क्रियापदानि रेखाङ्कितानि कुर्वन्तु। वार्तालापः एवम् अस्ति। भो रहीम, किं गृहं गम्यते? आम्, गच्छामि ननु। किं त्वया न आगम्यते? नैव, अहं तु अद्य पितृव्यगृहं गच्छामि। किं पुस्तकानि अपि तत्रैव नीयन्ते? आम्, रात्रौ गृहकार्यं करिष्यामि। किं लतया अपि न आगम्यते? नहि नहि, एषा आगच्छति एव। अनया तु भवता सह गम्यते। अस्मिन् वार्तालापे वाक्येषु क्रमशः गम्यते, आगम्यते, नीयन्ते, आगम्यते, गम्यते इत्यादीनि वाक्यानि कर्मणि आत्मनेपदे च सन्ति। अस्मिन् पाठे वयम् एतान् अंशान् पठितवन्तः। प्रारब्धः, अपरिसमाप्तश्च कालः, वर्तमानकालः। यथा बालकः पठति, वर्तमानकालार्थे लट् प्रयुज्यते। यथा सीता गायति इत्यत्र गायति इति लट्लकारे अस्ति। धातूनां द्वे पदे, परस्मैपदम् आत्मनेपदं च। यथा पचति, पच्यते। लकारे त्रयः पुरुषाः, प्रथमः, मध्यमः, उत्तमश्च। लकारे त्रीणि वचनानि, एकवचनं, द्विवचनं, बहुवचनं। वर्तमानसमीपस्थं भविष्यत्कालं भूतं च बोधयितुम् अपि लट्। यथा एषः आगच्छामि। प्रत्यहं पुनः पुनः क्रियासम्पादने लट्। यथा अहं प्रतिदिनं प्राणायामं करोमि। यावत् अव्ययेन प्रारब्धे उपवाक्ये लट्। यथा यावत् आगच्छामि तावत् अत्रैव तिष्ठतु। यदि इति अव्ययेन प्रारब्धे उपवाक्ये लट्। यथा यदि अधिकं खादति तर्हि रुग्णः भविष्यति। केचन धातवः परस्मैपदिनः, आत्मनेपदिनः, उभयपदिनः वा। यथा गच्छति, गम्यते, याचति, याचते। कर्मवाच्ये केवलम् आत्मनेपदमेव प्रयुज्यते। यथा रामेण गम्यते इति। मित्राणि, वर्तमानकालविषये यद्यपि इतोपि ज्ञातव्यम् अस्ति, तथापि एतावता पठितं विषयं यदि सम्यक्तया मनसि स्थापयामः तर्हि अग्रिमाः विषयाः अपि सरलतया ज्ञातुं शक्यन्ते। अत्र षष्ठस्य पाठस्य तृतीयः भागः समाप्तः भवति। षष्ठः पाठः अपि समाप्तः भवति। मिलामः अग्रिमे पाठे। धन्यवादः।